श्रीगुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। నాలుగవది అధ్యాయం 17వ శ్లోకం. दुर्गे स्मृता हरसि भीतिं दुर्गे स्मृता हरसि भीतिं दुर्गे स्मृता हरसि भीतिम् अशेषजन्तोः अशेषजन्तोः स्वस्थैः स्मृता मतिं स्वस्तैः स्मृता मतिम् अतीव शुभां ददासि अतीव शुभां ददासि दारिद्र्यदुःखभयहारिणि दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता दुर्गे स्मृता हरसि भीतिं दुर्गे स्मृता हरसि भीतिम् अशेषजन्तोः स्वस्थैः स्मृता मतिं स्वस्तैः स्मृता मतिम् अतीव शुभां ददासि अतीव शुभां ददासि दारिद्र्यदुःखभयहारिणि दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता दुर्गे स्मृता हरसि भीतिमशेषजन्तोः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभां ददासि स्वस्तैः स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणि का त्वदन्या दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता सर्वोपकारकरणाय सदाद्रचित्ता दुर्गे स्मृता हरसि भीतिमशेषजन्तोः
दुर्गे स्मृता हरसि भीतिमशेषजन्तोः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थै स्मृता मतिमतीव शुभां ददासि स्वस्ते स्मृता मतिमतीव शुभां ददासि स्वस्ते स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणिका त्वदन्या दारिद्र्य दुःख भयहारिणिका त्वदन्या दारिद्र्य दुःख भयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता सर्वोपकारकरणाय सदार्द्रचित्ता सर्वोपकारकरणाय सदार्द्रचित्ता दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थै स्मृता मतिमतीव शुभां ददासि दुर्गे स्मृता हरासि भीतमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि दुर्गे स्मृता हरसि भीतमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता दारिद्र्य दुःख भयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता दारिद्र्य दुःख भयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता முழுக்க சொல்றேன் दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थै स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता दुर्गे स्मृता हरसि भीतमशेषजन्तोः भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि दारिद्र्य दुःख भयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि दारिद्र्य दुःख भयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता येभिर्हतैर्जगदुपैति एभिर्हतैर्जगदुपैति एभिर्हतैर्जगदुपैति सुखं तथैते सुखं ततैते सुखं ततैते कुर्वन्तु नाम नरकाय कुर्वन्तु नाम नरकाय कुर्वन्तु नाम नरकाय चिराय पापम् चिराय पापं चिराय पापं सङ्ग्राममृत्युमधिगम्य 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 दिवं प्रयान्तु दिवं प्रयान्तु दिवं प्रयान्तु मत्वेति नूनमहितान् मत्वेति नूनमहितान् मत्वेति नूनमहितान्
विनिहंसि देवी विनिहंसि देवी विनिहंसि देवी येभिर्हतैर्जगदुपैति एभिरतैर्जगदुपैति एभिरतैर्जगदुपैति सुखं तथैते सुखं ततैते सुखं ततैते कुर्वन्तु नाम नरकाय कुर्वन्तु नाम नरकाय कुर्वन्तु नाम नरकाय चिराय पापम् चिराय पापं चिराय पापं सङ्ग्राममृत्युमधिगम्य संग्राममृत्युमधिगम्य संग्राममृत्युमधिगम्य दिवं प्रयान्तु धिवं प्रयान्तु धिवं प्रयान्तु मत्वेति नूनमहितान् मत्वेति नूनमहितान् मत्वेहि नूनमहितान् विनिहंसि देवि विनिहंसि देवि विनिहंसि देवि येभिर्हतैर्जगदुपैति सुखं तथैते एभिरतैर्जगदुपैति सुखं ततैते एभिरतैर्जगदुपैति सुखं ततैते कुर्वन्तु नाम नरकाय चिराय पापम् कुर्वन्तु नाम नरकाय चिराय पापम् कुर्वन्तु नाम नरकाय चिराय पापम् सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु संग्राममृत्युमधिगम्य धिवं प्रयान्तु संग्राममृत्युमधिगम्य धिवं प्रयान्तु दिवं अழுத்த வேண்டாம் दिवं प्रयान्तु दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवि मत्वेति नूनमहितान् विनिहंसि देवी मत्वेति नूनमहितान् विनिहंसि देवी येभिर्हतैर्जगदुपैति सुखं तथैते एभिरतैर्जगदुपैति सुखं ततैते एभिरतैर्जगदुपैति सुखं ततैते कुर्वन्तु नाम नरकाय चिराय पापम् कुर्वन्तु नाम नरकाय चिराय पापम् कुर्वन्तु नाम नरकाय चिराय पापम् सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु संग्राममृत्युमधिगम्य दिवं प्रयान्तु संग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवि मत्वेति नूनमहितान् विनिहंसि देवी मत्वेति नूनमहितान् विनिहंसि देवी येभिर्हतैर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापम् एभिरतैर्जगदुपैति सुखं ततैते कुर्वन्तु नाम नरकाय चिराय पापम् एभिरतैर्जगदुपैति सुखं ततैते कुर्वन्तु नाम नरकाय चिराय पापम् सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवि संग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवी
సంగ్రామమృత్యుమధిగమ్య దివం ప్రయాంతు మత్వేతి నూనమహితాన్ వినిహంసి దేవి. முழுக்க சொல்றேன். ఏభిర్హతైర్జగదుపైతి సుఖం తథైతే కుర్వంతు నామ నరకాయ చిరాయ పాపం సంగ్రామ మృత్యుమధిగమ్య దివం ప్రయాంతు మత్వేతి నూనమహితాన్ వినిహంసి దేవి. ఏభిరథైర్జగదుపైతి సుఖం తథైతే కుర్వంతు నామ నరకాయ చిరాయ పాపం సంగ్రామ మృత్యుమధిగమ్య దివం ప్రయాంతు మత్వేతి నూనమహితాన్ వినిహంసి దేవి. ఏభిరథైర్జగదుపైతి సుఖం తథైతే కుర్వంతు నామ నరకాయ చిరాయ పాపం సంగ్రామ మృత్యుమధిగమ్య దివం ప్రయాంతు మత్వేతి నూనమహితాన్ వినియంసి దేవి. దృష్ట్వైవ కిం న భవతి దృష్ట్వైవ కిం న భవతి దృష్ట్వైవ కిం న భవతి ప్రకరోతి భస్మ ప్రకరోతి భస్మ ప్రకరోతి భస్మ సర్వాసురానరిషు యత్ సర్వాసురానరిషియత్ సర్వాసురానరిషియత్ ప్రహినోషి శస్త్రం ప్రహినోషి శస్త్రం ప్రహినోషి శస్త్రం లోకాన్ ప్రయాంతు రిపవోపిః లోకాన్ ప్రయాంతు రిపవోపిః లోకాన్ ప్రయాంతు రిపవోపిః శస్త్రపూతాః శస్త్రభూతాః శస్త్రపూతాః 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 ఇత్థం మతిర్భవతి తేషు ఇత్తం మతిర్భవతి తేషు ఇత్తం మతిర్భవతి తేషు అహితేషు సాధ్వీ అహితేషు సాధ్వీ అహితేషు సాధ్వీ దృష్ట్వైవ కిన్న భవతి దృష్ట్వైవ కిం న భవతి దృష్ట్వైవ కిం న భవతి ప్రకరోతి భస్మ ప్రకరోతి భస్మ ప్రకరోతి భస్మ సర్వాసురానరిషు యత్ సర్వాసురానరిషు యత్ సర్వాసురానరిషు యత్ ప్రహినోషి శస్త్రం ప్రహినోషి శస్త్రం ప్రహినోషి శస్త్రం లోకాన్ ప్రయాంతు రిపవోపిః లోకాన్ ప్రయాంతు రిపవోపిః లోకాన్ ప్రయాంతు రిపవోపిః శస్త్రపూతాః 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 ఇత్థం మతిర్భవతి తేషు ఇత్తం మతిర్భవతి తేషు ఇత్తం మతిర్భవతి తేషు అహితేషు సాధ్వీ అహితేషు సాధ్వీ అహితేషు సాధ్వీ దృష్ట్వైవ కిన్న భవతి ప్రకరోతి భస్మ దృష్ట్వైవ కిం న భవతి ప్రకరోతి భస్మ దృష్ట్వైవ కిం న భవతి ప్రకరోతి భస్మ సర్వాసురానరిషు యత్ ప్రహినోషి శస్త్రం సర్వాసురానరిషు యత్ ప్రహినోషి శస్త్రం సర్వాసురానరిషు యత్ ప్రహినోషి శస్త్రం లోకాన్ ప్రయాంతు రిపవోపిః శస్త్రపూతాః
लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूताः लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूताः इत्थं मतिर्भवति तेष्वहितेषु साध्वी इत्थं मतिर्भवति तेष्वहितेषु साध्वी इत्थं मतिर्भवति तेष्वहितेषु साध्वी दृष्ट्वैव किन्न भवति प्रकरोति भस्म दृष्ट्वैव किं न भवति प्रकरोति भस्म दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरानरिषु यत्प्रहिणोषि शस्त्रम् सर्वासुरानरिषु यत् प्रहिणोषि शस्त्रम् सर्वासुरानरिषु यत् प्रहिणोषि शस्त्रम् लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूताः लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूताः लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूताः इत्थं मतिर्भवति तेष्वहितेषु साध्वी इत्थं मतिर्भवति तेष्वहितेषु साध्वी इत्थं मतिर्भवति तेष्वहितेषु साध्वी दृष्ट्वैव किन्न भवति प्रकरोति भस्म सर्वासुरानरिषु यत्प्रहिणोषि शस्त्रम् दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरानरिषु यत् प्रहिणोषि शस्त्रम् दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरानरिषु यत् प्रहिणोषि शस्त्रम् लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूताः इत्थं मतिर्भवति तेष्वहितेषु साध्वी लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूताः इत्थं मतिर्भवति तेष्वहितेषु साध्वी लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूताः इत्थं मतिर्भवति तेष्वहितेषु साध्वी முழுக்க சொல்றேன் दृष्ट्वैव किन्न भवति प्रकरोति भस्म सर्वासुरानरिषु यत्प्रहिणोषि शस्त्रम् लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूताः इत्थं मतिर्भवति तेष्वहितेषु साध्वी दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरानरिषु यत् प्रहिणोषि शस्त्रम् लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूताः इत्थं मतिर्भवति तेष्वहितेषु साध्वी दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरानरिषु यत् प्रहिणोषि शस्त्रम् लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूताः इत्थं मतिर्भवति तेष्वहितेषु साध्वी खड्गप्रभानिकरविस्फुरणैः खड्गप्रभा निकरविस्फुरणैः खड्गप्रभा निकरविस्फुरणैः तथोग्रैः ततोग्रैः शूलाग्रकान्तिनिवहेन शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् दृशोऽसुराणाम्
दृशोऽसुराणाम् यन्नागता विलयमंशुमत् यन्नागता विलयमं सुमति मत् सुमत् आ, यन्नागता विलय विलयमं सुमत् इन्दुखण्ड इन्दुकण्ठ इन्दुकण्ठ योग्याननं तव विलोकयताम् योग्याननं तव विलोकयताम् योग्याननं तव विलोकयताम् तदेतत् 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 खड्गप्रभानिकरविस्फुरणैः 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 तथोग्रैः ततोग्रैः ततोग्रैः शूलाग्रकान्तिनिवहेन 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 दृशोऽसुराणाम् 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 यन्नागता विलयमंशुमत् यन्नागता विलयमं सुमत् यन्नागता विलयमं सुमत् इन्दुखण्ड इन्दुकण्ड इन्दुकण्ड योग्याननं तव विलोकयताम् योग्याननं तव विलोकयताम् योग्याननं तव विलोकयताम् तदेतत् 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 खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः खड्गप्रभानिकरविस्फुरणैस्तदोग्रैः खड्गप्रभानिकरविस्फुरणैस्ततोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् यन्नागता विलयमंशुमदिन्दुखण्ड यन्नागता विलयमं सुमधिन्दुकण्ड यन्नागता विलयमं सुमधिन्दुकण्ड योग्याननं तव विलोकयतां तदेतत् योग्याननं तव विलोकयतां तदेतत् योग्याननं तव विलोकयतां तदेतत् खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः खड्गप्रभानिकरविस्फुरणैस्तदोग्रैः खड्गप्रभानिकरविस्फुरणैस्तदोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् यन्नागता विलयमंशुमदिन्दुखण्ड यन्नागता विलयमं सुमदिन्दुकण्ड यन्नागता विलयमं सुमदिन्दुकण्ड योग्याननं तव विलोकयतां तदेतत् योग्याननं तव विलोकयतां तदेतत्
योग्याननं तव विलोकयतां तदेतत् खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् खड्गप्रभानिकरविस्फुरणैस्ततोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् खड्गप्रभानिकरविस्फुरणैस्ततोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् यन्नागता विलयमंशुमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत् यन्नागता विलयमं सुमदिन्दुकण्ड योग्याननं तव विलोकयतां तदेतत् यन्नागता विलयमं सुमदिन्दुकण्ड योग्याननं तव विलोकयतां तदेतत् முழுக்க சொல்றேன் खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् यन्नागता विलयमंशुमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत् खड्गप्रभानिकरविस्फुरणैस्ततोग्रैः शूलाग्रकान्तिनिवहेन धृतोऽसुराणाम् यन्नागता विलयमंशुमदिन्दुकण्ड योग्याननं तव विलोकयतां तदेतत् खड्गप्रभानिकरविस्फुरणैस्ततोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् यन्नागता विलयमंशुमदिन्दुकण्ड योग्याननं तव विलोकयतां तदेतत् இந்த 4 ஸ்லோகங்கள் வரிசையா சொல்றேன் दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृतामतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता येभिर्हतैर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापं सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवि दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरानरिषु यत्प्रहिणोषि शस्त्रं लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूताः इत्थं मतिर्भवति तेष्वहितेषु साध्वी खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणां यन्नागता विलयमंशुमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत् वागीशाद्यासु मनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः।